गणेशपुराणं क्रीडाखण्ड त्रिंशोऽध्यायः वामनावतारकथा। कवच बलिस्तु हरिभक्तत्वान् न किञ्चित् अन्वतप्यत वेदाङ्गवित्प्राज्ञः सर्वशास्त्रविशारदः परनिन्दा परद्रव्य परद्रोह पराङ्मुखः दाता यज्वामानयिता मान्यानां परमादरात् गच्छन् वदन् स्वपन् भुञ्जस्तिष्ठन्नपि जपन् पिबन् ध्यायति स्म हरिं नित्यं भक्त्या संस्थिरचेतसा एकदा शुक्रमाहूय परिपूज्य यथाविधि पप्रच्छ तं बलिर्नीतिं शक्रो भुङ्क्ते मरावतीम् कथं च भागो नास्माकं भ्रातृत्वे सततं स्थिते इति मे संशयं प्राज्ञश्चेत्तुमर्हस्य शेषतः। शुक्रवाच तव पूर्वैरेतदर्थं कृतं वैरं निरन्तरम् सुरैः सार्धं महाभाग ते सर्वे नाशमापिताः देवैर्विष्णु सहायैस्तु नानामाया बलाश्रयात् त्यक्त्वा वैरं भवान् साधु यजतां शतसंख्यया तत्पुण्यस्य बलादेन्द्रं पदं पूर्णमवाप्स्यसि। बलिर्वाच सम्यक् उक्तं त्वया ब्राह्मणनीतिशास्त्रविशारद साम्नोदानविधेर्भेदात् जगन्यो निग्रहो मतः सोऽपि पुण्ये बलात् सिद्ध्येत् तस्मात् पुण्यं दृढं मतम्। कवच एवं स निश्चयं कृत्वा वसिष्ठादीन् समाह्रयत् भृक्वार्धीश्च मुनीन् पूज्य सुमुहूर्ते समारभत यज्ञं महासमारम्भं सर्वानन्दकरं परं सर्वे ते यज्ञकुण्डानि प्राची साधनपूर्वकं चक्रुश्च कारयामासुर्यज्ञे सम्भारसञ्चयान् वेदिकामण्डपादींश्च भूमिशोधनपूर्वकम् कृत्वाभ्युदयिकं श्राद्धं स्वस्तिवाचनपूर्वकं मातॄणां पूजनं कृत्वा स्थापयामासुरादरात् मन्त्रैर्नानाविधैर्विप्राः सर्वामण्डपदेवताः रेजाते दम्पती तत्र श्वेतवस्त्रावलङ्कृता अमात्यराजसुहृदां पौराणां च गणैर्वृता सम्मानितस्त्रियोपश्यन् गवाक्षस्थं महोत्सवम् अन्वारब्धा ब्राह्मणास्ते पूर्वाङ्गानि न्यवर्तयन् आलभन्त पशुं वेद कल्पवाक्यानुसारतः तत्तद्देवाय तन्मन्त्रैर्जुह्रुति स्म विधानतः
यज्ञवाटे चतुर्द्वारं सर्वेषामणिवारिते आयान्ति यान्ति सर्वेऽपि पूजितास्त्रिविधा जनाः विवदन्ते महावादैरेकतो विदुषां जनाः नृत्यन्त्यप्सरसोऽन्यत्र पठन्ते वैदिका कृतः गायन्ति वैष्णवाशैव मृदङ्गतालवादनैः भुञ्जते ब्राह्मणा स्वेच्छा भोजनं षड्रसैक्वचेत् कथयन्ति कथानाना कथा शृण्वन्ति मोदकाः एवं सुवितते यज्ञे वसिष्ठाद्या महर्षयः वसोर्धारां सुमहतीं पातयामासुरग्निषु उत्तराङ्गाणि सम्पाद्य रथेतो स्थाप्य दम्पतीं कर्तुं चावभृतस्नानं सर्वे लोका विनिर्ययुः नानावादित्रनिर्घोषैर्वरबन्दिरवैरपीं वेदघोषैर्बहुविधैः सामगानैर्हरिप्रियैः स्नात्वा गत्यः करिं सोत तोषयामास तान् द्विजान् अनेकरत्ननिचयैर्धनैर्वस्त्रैरनेकशः गोभिरश्वैर्गजैर्गन्धैरिच्छाविषयपूरणैः एकोनशतमेवं ते तस्य यज्ञानपारयन् शते यज्ञे समारब्धे शक्रश्चिन्तां परां यया कणीयांसं सशरणं स्वपदभ्रंश शङ्कया क्षीरसागरमध्यस्थं शेषशायिनमीश्वरम् मया संवाहितपदं सेव्यमानं सुरैरपि गीयमानं नारदेन वीणाहस्तेन सादरम् तुम्बुरु प्रमुखैरन्यैरप्सरो गणकिन्नरैः अस्तौ दशौ हरिर्दृष्ट्वा तं हरिं स्वेष्टसिद्धये प्रणम्य सम्पुटं कृत्वा पाण्योर्भावेन सादरम् शक्रवाच नमोऽनन्तशक्ते नमो विश्वयोने नमो विश्वभर्त्रे नमो विश्वकर्त्रे नमो दैत्यहन्त्रे नमोऽनेकरूप नमः शक्तचित्तार्थदायास्तु नित्यम् कवच एवं स्तुत्वा ब्रवीदेनं वासवो बलिचेष्टितम् बलिर्विरोचनसुतो विख्यातो भुवनत्रये ग्रहीष्यति मपदं मक्काच्चत गुणादयम् यावत्तस्य भवेद्वाणी सर्वं ज्ञातं तु विष्णुना तत ऊचे स भगवान् इन्द्रं सङ्कटचिन्तय मम भक्त बलिशक्र तपस्वी विजितेन्द्रियः तपस फलमेतेन भोक्तव्यं श्रुतिवाक्यतः न जायते वृथा कर्म शुभं वा यदेवाशुभम् साधयिष्ये भवत्कार्यं स्थिरीकुरु मनोहरे ततः स गर्भतां पेदे आदित्यजठरे विभुः
सुषुवे नवमे मासि सदितिस्तनयं शुभम् प्रभया तस्य ते दीपा निष्प्रभत्वमुपागतन् स्नात्वा शीतजलेनाशु जातकर्मं यथाविधि चकार कश्यपो धीमान् स्वस्ति वाचनपूर्वकम् कृत्वा पितृमहायज्ञं मातृपूजनपूर्वकम् ददर्श बालकं पश्चात् प्राशयित्वा घृतं मधु ह्रस्वं पृथुलमूर्धाणं लघुपादं बृहत्तनुं दिव्यज्ञानसमायुक्तं दिव्यं देहं चतुर्भुजम् नानालङ्कारसंयुक्तं ज्ञात्वा विष्णुमथनमत् उवाच च प्रसन्नात्मा तपोवंशोऽद्य चक्षुषी ज्ञानं तथा श्रमो धन्यो धरा स्वर्गो रसातलम् धन्यस्तद्दर्शनादेते सच्चिदानन्दरूपिणः कवच एवमाकर्ण्य तद्वाक्यमुवाच जगदीश्वरः अदित्यास्तपसा तुष्टः पुत्रत्वम् अहमागतः हर्तुं भूभारमतुलं ज्येष्ठकार्यं च साधितुम् इत्युक्त्वा प्राकृतो भूत्वा रुदत्स्थन्यं पपावथ नाम निष्क्रमणं कर्म चक्रेन्न प्राशनं मुनिः तृतीये चोलमब्धे स पञ्चमे व्रतबन्धनम् तृतीये चोलमब्धे स पञ्चमे व्रतबन्धनम् इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते वामनावतारकथनं नाम 30 अध्यायः।